नारायणपरो व्यक्तादण्डमव्यक्तसम्भवम् अण्डस्यान्दस्त्विमे लोकाः सप्तद्वीपाच्च मेदिनी। ॐ शान्ति शान्ति शान्तिः। श्रीभगवानुवाच, कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः, ऋतेऽपि त्वा न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योधाः। कालोऽस्मीति कालोऽस्मि लोकक्षयकृत् लोकानां क्षयं करोतीति, लोकक्षयकृत् प्रवृद्धो वृद्धिं गतो यदर्थं प्रवृद्धः तच्छृणु। लोकान् समाहर्तुं संहर्तुम् इह अस्मिन् काले प्रवृत्तः, ऋतेऽपि विनापि त्वां न भविष्यन्ति भीष्मद्रोणकर्णप्रभृतयः सर्वे येभ्यः तव आशंका, ये अवस्थिताः प्रत्यनीयेषु आनीकमानीकं प्रति आनीकेषु प्रतिपक्षभूतेषु आनीकेषु योधाः योद्धारः। यस्मादेवं तस्मात्त्वमुत्तिष्ठ यशो लभस्व, जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्। मयैवेते निहता पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। तस्मात्त्वमुत्तिष्ठ भीष्मद्रोणप्रभृतयो अतिरथा अजेया देवैरपि अर्जुनेन जिता इति यशो लभस्व, केवलं पुण्यैर्हि तत्प्राप्यते। जित्वा शत्रून् दुर्योधनप्रभृतीन् भुङ्क्ष्व राज्यं समृद्धम् असपत्नम् अकण्टकम्। मयैव एते निहता निश्चयेन हताः प्राणैर्वियोजिताः पूर्वमेव निमित्तमात्रं भव त्वं हे सव्यसाचिन्। सव्येन वामेनापि हस्तेन शराणां क्षेपात् सव्यसाचीत्युच्यते अर्जुनः। द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान्, मया हतांस्त्वं जहिमा व्यथिष्ठा, युद्ध्यस्वजेतासिरणे सपत्नान्। द्रोणं च इति द्रोणं च एषु येषु योधेषु अर्जुनस्य आशंका स्तान् तान् व्यपदिशति भगवान् मया हतानिति। तत्र द्रोणभीष्मयोस्तावत् प्रसिद्धम् आशंकाकारणं द्रोणो धनुर्वेद आचार्यो दिव्यास्त्रसम्पन्नः आत्मनश्च विशेषतो गुरुर्गरिष्ठो भीष्मः स्वच्छन्दमृत्युः दिव्यास्त्रसम्पन्नश्च परशुरामेण द्वन्द्वयुद्धमागमत् न च पराजितः। तथा जयद्रथो यस्य पिता तपश्चरति मम पुत्रस्य शिरो भूमौ पातयिष्यति यः तस्यापि शिरः पतिष्यतीति। कर्णोऽपि वासवदत्तया शक्त्या तु अमोघया सम्पन्नः सूर्यपुत्रः कानीनो यतो अतः तन्नाम्नैव निर्देशः। मया हतांस्त्वं जहि निमित्तमात्रेण मां व्यतिष्ठाः, तेभ्यो भयं माकार्षीर्, युद्ध्यस्व जेदासि दुर्योधनप्रभृतीन् रणे युद्धे सपत्नान् शत्रून्। सञ्जय उवाच,
एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानकिरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गतं भेदभेद प्रणम्य एतच्छ्रुत्वेति एतच्छ्रुत्वा वचनं केशवस्य पूर्वोक्तं कृताञ्जलिः सन् वेपमानः कंपमानः किरीटी नमस्कृत्वा भूयः पुनरेव आहा उक्तवान् कृष्णं सगद्गतं भयाविष्टस्य दुःखाभिघातात् स्नेहाविष्टस्य च हर्षोद्भवात् अश्रुपूर्णनेत्रत्वे सति श्लेष्मणा कंठावरोधः ततश्च वाचो अपाटवं मन्दशब्दत्वं यत् सगद्गतः तेन सह वर्तत इति सगद्गतं वचनमाह इति वचनक्रियाविशेषणमेतत् भीतभीतः पुनःपुनर्भयाविष्टचेताः सन् प्रणम्य प्रह्वीभूत्वा आह इति व्यवहितेन सम्बन्धः अत्र अवसरे सञ्जयवचनं स अभिप्रायं कथं द्रोणादिषु अर्जुनेन निहतेषु अजेयेषु चतुषु निराश्रयो दुर्योधनो निहत एव इति मत्वा धृतराष्ट्रो जयं प्रति निराशः सन् सन्धिं करिष्यति ततः शान्तिरुभयेषां भविष्यतीति तदपि नाश्रौषीत् धृतराष्ट्रो भवितव्यवशात् अर्जुन उवाच स्थाने हृषीकेश तव प्रकृत्या जगत् प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः स्थाने इति स्थाने युक्तं किं तत् तव प्रकृत्या त्वन्माहात्म्यकीर्तनेन श्रुतेन हे हृषीकेश यज्जगत्प्रहृष्यति प्रहर्षमुपैति तत्स्थाने युक्तमित्यर्थः अथवा विषयविशेषाणां स्थान इति युक्तो हर्षादिविषयो भगवान् यतः ईश्वरः सर्वात्मा सर्वभूतसुहृच्चैति तथा अनुरज्यते अनुरागं च उपैति तच्च विषयः इति व्याख्येयम् किञ्च रक्षांसि भीतानि भयाविष्टानि दिशो द्रवन्ति गच्छन्ति तच्च स्थाने विषये सर्वे नमस्यन्ति नमस्कुर्वन्ति च सिद्धसङ्घाः सिद्धानां समुदायाः कपिलादीनां तच्च स्थाने भगवतो हर्षादिविषयत्वे हेतुं दर्शयति कस्माच्च तेन ननमेरन्महात्मन् गिरीयसे ब्रह्मणोऽप्यादिकर्त्रे आनन्ददेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् कस्माच्च हेतोः ते तुभ्यं न नमेरन् न नमस्कुर्युः हे महात्मन् गिरीयसे गुरुतराय यतो ब्रह्मणो हिरण्यगर्भस्यापि आदिकर्त्रा कारणम् अतः तस्मादादिकर्त्रे कथमेते न नमस्कुर्यु अतो हर्षादीनां नमस्कारस्य च स्थानं त्वमर्हो विषयः इत्यर्थः हे अनन्तदेवेश जगन्निवास त्वमक्षरं तत्परं यद्वेदान्तेषु श्रूयते किं तत् सदसत् यद्विद्यमानम् असच्च यत्र नास्ति इति बुद्धिः ते उपधानभूते सदसति यस्य अक्षरस्य यद्वारेण सदसति इत्युपचर्यते सदसत् इत्युपचर्यते परमार्थतः तु
सदसतः परम तत् यदक्षरं वेदविदो वदन्ति तत्त्वमेव नान्यदित्यभिप्रायः। पुनरपि स्तौति त्वमादिदेव पुरुष पुराणस्त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया तदं विश्वमनन्दरूप। त्वमादिदेवो जगतः सृष्टृत्वात् पुरुषः पुरिशयनात् पुराणश्चिरन्तनः त्वमेव अस्य विश्वस्य परं प्रकृष्टं निधानम्। निधीयते अस्मिन् जगत् सर्वं महाप्रलयादौ इति किञ्च वेत्तासि वेदितासि सर्वस्यैव वेद्यजातस्य यच्च वेद्यं वेदनार्हं तच्च असि। परं च धामा परमं पदं वैष्णवं त्वया तदं व्याप्तं विश्वं समस्तं अनन्दरूप। अन्धो न विद्यते तव रूपाणां किञ्च वायुर्यमोऽग्निर्वरुणश्शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च। नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। वायुस्त्वं यमश्च अग्निर्वरुणो अपाम्पतिः शशाङ्कश्चन्द्रमाः प्रजापतिस्त्वं कश्यपातिः प्रपितामहश्च पितामहस्यापि पिता प्रपितामहो ब्रह्मणोऽपि पितेत्यर्थः। नमो नमस्ते तुभ्यमस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते। बहुशो नमस्कारक्रियाभ्यासावृत्तिगणनं कृत्वसुजोच्यते पुनश्च भूयोऽपि श्रद्धाभक्त्यतिशयात् अपरितोषम् आत्मनो दर्शयति। तथा नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्दवीर्यामितविक्रमस्त्वम् सर्वं समाप्नोषि ततोऽसि सर्वः। नमः पुरस्ताद् पूर्वस्यां दिशि तुभ्यम् अथ पृष्ठतस्ते पृष्ठतोऽपि च ते नमोऽस्तु ते सर्वतः एव सर्वासु दिक्षु सर्वत्र स्थिताय हे सर्व अनन्दवीर्या अमितविक्रम अनन्तं वीर्यम् अस्य अमितो विक्रमो अस्य वीर्यं सामर्थ्यं विक्रमः पराक्रमः। वीर्यवानपि कश्चित् शस्त्रादिविषये न पराक्रमते मन्दपराक्रमो वा। त्वं तु अनन्तवीर्यो अमितविक्रमश्च इति अनन्तवीर्यामितविक्रमः। सर्वं समस्तं जगत् समाप्नोषि सम्यग् एकेन आत्मना व्याप्नोषि यतः तस्मात् असि भवसि। सर्वः त्वया विना भूतं न किञ्चिदस्तीत्यर्थः। यदोऽहं त्वन्माहात्म्य अपरिज्ञान अपराध्यतः सखेदि मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदम् मया प्रमादात् प्रणयेन वापि। सखा समानवया इति मत्वा ज्ञात्वा विपरीतबुद्ध्या प्रसभम् अभिभूय प्रसह्य यदुक्तं हे कृष्ण हे यादव हे सखेति च अजानता अज्ञानिना मूढेन किम् अजानता इत्याह महिमानं च किम् अजानता इत्याह महिमानं माहात्म्यं तव इदं ईश्वरस्य विश्वरूपं। तवेदं महिमानं अजानतेति वैयधिकरण्येन सम्बन्धः। तव इममिति पाठो यद्यस्ति तदा सामानाधिकरण्यमेव मया प्रमादात् विक्षिप्तचित्ततया प्रणयेन वापि। प्रणयो नाम
स्नेह निमित्तो विश्रम्भः तेनापि कारणेन यदुक्तवानस्मि। यच्चावहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोऽधवाप्यच्युत तत्समक्षं तक्षामये त्वामहमप्रमेयम्। यच्चेति यच्च अवहासार्थं परिहासप्रयोजनाय असत्कृतः परिभूतोऽसि भवसि क्व विहारशय्यासनभोजनेषु। विहरणं विहारः पादव्यायामः शयनं शय्या आसनमास्थायिका भोजनम् अधनम् इत्येतेषु विहारशय्यासनभोजनेषु एकः परोक्षः सन् असत्कृतोऽसि परिभूतोऽसि अथवा अपि हे अच्युत। तत्समक्षं तत्शब्दः क्रियाविशेषणार्थः प्रत्यक्षं वा सत्कृतोऽसि तत्सर्वम् अपराधजातम् क्षामये क्षमां कारये त्वामहमप्रमेयं प्रमाणातीतम्। यतस्त्वं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यधिककुतोऽन्यो लोकत्रयेऽप्यप्रतिमप्रभाव। पितासि जनैदासि लोकस्य प्राणिजातस्य चराचरस्य स्थावरजङ्गमस्य न केवलं त्वमस्य जगतः पिता पूज्यश्च पूजार्हो यतो गुरुर्गरीयान् गुरुतरः। कस्मात् गुरुतरस्त्वमित्याह न च त्वत्समः त्वत्तुल्यो अन्योऽस्ति। न हि ईश्वरद्वयं सम्भवति अनेकेश्वरत्वे व्यवहार अनुपपत्तेः। त्वत्सम एव तावदन्यो न सम्भवति। कुतः एव अन्यो अभ्यधिकः स्यात्? लोकत्रयेऽपि सर्वस्मिन् अप्रतिमप्रभाव। प्रतिमीयते यया सा प्रतिमा, न विद्यते प्रतिमा यस्य तव प्रभावस्य सत्त्वम् अप्रतिमप्रभावो। हे अप्रतिमप्रभाव, निरतिशयप्रभाव इत्यर्थः। यद एवं तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीशमीड्यं पितेव पुत्रस्य सखेव सख्युः प्रियप्रियायार्हसि देव सोढुम्। तस्मात् प्रणम्य नमस्कृत्य प्रणिधाय प्रकर्षेण नीचैर्धृत्वा कायं शरीरं प्रसादये प्रसादं कारये त्वामहमीशम् ईशितारम् ईड्यं स्तुत्यं त्वं पुनः पुत्रस्य अपराधं पिता यथा क्षमते सर्वं सखेव च सख्युरपराधं यथा वा प्रियः प्रियाया अपराधं क्षमत एवमर्हसि हे देव सोढुं प्रसहितुं क्षन्तुमित्यर्थः। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। अदृष्टपूर्वमिति अदृष्टपूर्वं न कदाचिदपि दृष्टपूर्वमिदं विश्वरूपं तव मया अन्यैर्वा। तदहं दृष्ट्वा हृषितोऽस्मि भयेन च प्रव्यथितं मनो मे अतः तदेव मे मम दर्शय हे देव रूपं यन्मत्सखं प्रसीददेवेश जगन्निवास। जगतो निवासो जगन्निवासो हे जगन्निवास। किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन
सहस्रबाहो भव विश्वमूर्ते। किरीटिनमिति किरीटिनम किरीटवन्तम् तथा गतिनम गतावन्तम् चक्रहस्तम् इच्छामि। त्वाम् प्रार्थये त्वाम् द्रष्टुम् अहम् तथैव पूर्ववदित्यर्थः। यद एवं तस्मात् तेनैव रूपेण वसुदेव पुत्र रूपेण चतुर्भुजेन सहस्रबाहो वार्तमानिकेन विश्वरूपेण भव विश्वमूर्त उपसंहृत्य विश्वरूपं तेनैव रूपेण वसुदेव पुत्र रूपेण भव इत्यर्थः। अर्जुनं भीदम् उपलभ्य उपसंहृत्य विश्वरूपं प्रियवचनेन आश्वासयन् श्री भगवानुवाच। मया प्रसन्नेन तवार्जुनेतं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्दमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम्। मया प्रसन्नेन प्रसादो नाम त्वयि अनुग्रह बुद्धिः तद्वदा प्रसन्नेन मया तव हे अर्जुन इदं परं रूपं विश्वरूपं दर्शितम् आत्मयोगात् आत्मनः ऐश्वर्यस्य सामर्थ्यात् तेजोमयं तेजप्रायं विश्वं समस्तम् अनन्तम् अन्तरहितम् आदौ भवम् आद्यं यद्रूपं मे मम त्वदन्येन त्वत्तो अन्येन केनचित् न दृष्टपूर्वम्। आत्मनो मम रूपदर्शनेन कृतार्थः एव त्वं संवृत्तः इति तस्तौति। न वेदयज्ञाध्ययनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीर। न वेदयज्ञाध्ययनैर् न दानैर् चतुर्णामपि वेदानाम् अध्ययनैर् यथावत् यज्ञाध्ययनैश्च वेदाध्ययनैरेव यज्ञाध्ययनस्य सिद्धत्वात् पृथक् यज्ञाध्ययनग्रहणं यज्ञविज्ञान उपलक्षणार्थम्। तथा न दानैर् तुला पुरुषादिभिर् न च क्रियाभिर् अग्निहोत्रादिभिः श्रौदादिभिर् नापि तपोभिरुग्रैः चांद्रायणादिभिर् उग्रैर्घोरैरेवं रूपो यथा दर्शितं विश्वरूपं यस्य सोऽहम् एवं रूपः शक्यो न शक्यो अहं नृलोके मनुष्यलोके द्रष्टुं त्वदन्येन त्वत्तो अन्येन कुरु प्रवीर। मा ते व्यथामाच्च विमूढभावो दृष्ट्वा रूपं घोरमीदृक्ममेदं व्यपेदभिप्रीतमनात् पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। माते व्यथेति माते व्यथा मा भूत्ते भयं माच्च विमूढभावो विमूढचित्तता दृष्ट्वा उपलभ्य रूपं घोरं ईदृक् यथा दर्शितं ममेदं व्यपेदभिर्विगतभयः प्रीतमनाश्च सन् पुनर्भूयस्त्वं तदेव चतुर्भुजं शङ्खचक्रगदाधरं तव इष्टं रूपमिदं प्रपश्य। सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्यवपुर्महात्मा। इत्यर्जुनमिति इत्येवम् अर्जुनं वासुदेवः तथाभूतं वचनमुक्त्वा स्वकं वासुदेवगृहे जातं रूपं दर्शयामास दर्शितवान्। भूयः पुनराश्वासयामास च आश्वासितवांश्च भीदं एनं भूत्वा पुनः सौम्यवपुः प्रसन्नदेहो महात्मा। अर्जुन उवाच
दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेता प्रकृतिं गतः दृष्ट्वेदमिति दृष्ट्वेदं मानुषं रूपं मत्सखं प्रसन्नं तव सौम्यं जनार्दन इदानीम् अधुना अस्मि संवृत्तः संजातः किं सचेताः प्रसन्नचित्तः प्रकृतिं स्वभावं गतश्च अस्मि श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकांक्षिणः सुदुर्दर्शमिति सुदुर्दर्शं सुष्ठु दुःखेन दर्शनमस्यैति सुदुर्दर्शम् इदं रूपं दृष्टवानसि यन्मम देवा अपि अस्य मम रूपस्य नित्यं सर्वदा दर्शनकांक्षिणो दर्शनेप्सवोऽपि न त्वमिव दृष्टवन्तो न द्रक्ष्यन्ति च इत्यभिप्रायः कस्मात् नाहं वेदैर्न तपसा न दानेन न चेज्यया शक्य एवं विधो द्रष्टुं दृष्टवानसि मां यथा नाहं वेदैर् ऋग् यजुस्सामाधर्व वेदैश्चतुर्भिरपि न तपसा उग्रेण चान्द्रायणादिना न दानेन गोभूहिरण्यादिना न च इज्जया यज्ञेन पूजया वा शक्य एवं विधः तथा दर्शितप्रकारो द्रष्टुं दृष्टवानसि मां यथा त्वं कथं पुनः शक्य इत्युच्यते भक्त्या त्वनन्यया शक्य अहमेवं विधोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप भक्त्या तु किं विशिष्टया इत्याह अनन्यया अपृथक्भूतया भगवतो अन्यत्र पृथक् न कदाचिदपि या भवति सा तु अनन्या भक्तिः सर्वैरपि करणैर्वासुदेवादन्ये न उपलभ्यते यया सा अनन्या भक्तिः तया भक्त्या शक्यो अहम् एवं विधो विश्वरूपप्रकारो हे अर्जुन ज्ञातुं शास्त्रतो न केवलं ज्ञातुं शास्त्रतो द्रष्टुं च साक्षात्कर्तुं च तत्त्वेन तत्त्वतः प्रवेष्टुं च मोक्षं च गन्तुं परन्तप अधुना सर्वस्य गीताशास्त्रस्य सारभूतो अर्थो निःश्रेयसार्थो अनुष्ठेयत्वेन समुच्चित्य उच्यते मत्कर्म गृह्मत्परमो मद्भक्तसङ्गवर्जितः निर्वैरः सर्वभूतेषु यसमामेति पाण्डव इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः मत्कर्मकृत् मदर्थं कर्म मत्कर्म तत्करोतीति मत्कर्मकृत् मत्परमः करोति भृत्यः स्वामिकर्म न तु आत्मनः परमा प्रेत्यगन्तव्या गतिरिति स्वामिनं प्रतिपद्यते अयं तु मत्कर्मकृत् मामेव परमां गतिं प्रतिपद्यत इति मत्परमो अहं परमः परागतिर्यस्य सोऽयं मत्परमं तथा मद्भक्तो मामेव सर्वप्रकारैः सर्वात्मना सर्वोत्साहेन भजत इति मद्भक्तः सङ्गवर्जितो धनपुत्रमित्रकलत्रबन्धुवर्गेषु सङ्गवर्जितः सङ्गः प्रीतिः स्नेहः तद्वर्जितो निर्वैरो निर्गतवैरः सर्वभूतेषु शत्रुभावरहितः आत्मनो अत्यन्त अपकारप्रवृत्तेषु अपि
यः ईदृशो मद्भक्तः समामेत्य अहमेव तस्य परागतिर् नान्या गतिः काचित् भवति अयम् तवोपदेशः इष्टो मया उपदिष्टो हे पांडवेति इति श्रीमत्परमहंसपरिव्राजकाचार्य गोविंद भगवत पूज्यपाद शिष्य श्रीमच्छंकर भगवत कृतो श्री भगवत गीता भाष्ये विश्वरूप दर्शन योगो नाम एकादशोध्यायः ॐ नारायण परो व्यक्तादण्डमव्यक्तसंभवम् अण्डस्यान्दस्त्विमे लोकाः सप्तद्वीपाच्च मेदिनी ॐ शान्तिः शान्तिः।